रौद्रार्हन्ति चणैरूण्यैर्महर्षिभिर्हृदिवन्तोष्टूयमानोऽप्यगुणोऽपि भ्रुविजयतेतराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते आत्मनेपदप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र 12 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ तावत् विगतपाठे आरब्धस्य वृत्तिसर्गतायनेषु क्रमः इत्येतस्य सूत्रस्य अवशिष्टेषु अर्थेषु उदाहरणानि दृष्टवन्तः। तत्र उक्तं सर्गः उत्साहः अध्ययनाय क्रमते उत्सहते इति अर्थः। क्रमन्ते अस्मिन् शास्त्राणि स्फीतानि भवन्ति इत्यर्थः। क्रमन्ते इति तायनार्थे इदमुदाहरणं दृष्टं। ततः सूत्रं पठितम् उपपराभ्यां। तत्र वृत्त्यादिषु आभ्यामेव क्रमेः न तु उपसर्गान्तरपूर्वात्। किम् आत्मनेपदविधानम् इति भावः। उपक्रमते पराक्रमते इति उदाहरणद्वयं दृष्टम्। अन्यः उपसर्गश्चेत् तर्हि तु परस्मैपदत्वमेव नेह सङ्क्रामति इति उक्तम्। ततः आङ् उद्गमने इति सूत्रं पठितम्। उद्गमनार्थे आङ्पूर्वकात् क्रमधातोः आत्मनेपदं भवति इति सूत्रस्य अर्थः ज्ञातः। आक्रमते सूर्यः उदयते इत्यर्थः। ततः ज्योतिरुद्गमन इति वाच्यं नेह आक्रामति धूमो हर्म्यतलात्। ज्योतिषः उद्गमने एव इदमात्मनेपदं वक्तव्यम्। ततः सूत्रं पठितं वेः पादविहरणे। पादविहरणार्थे वि इत्येतस्मात् परतः क्रम इति धातोः आत्मनेपदं भवति। साधु विक्रमते वाजी इति अर्थात् सम्यक्तया पादनिक्षेपं करोति इति। पादविहरणे किं विक्रामति सन्धिः इत्युक्तं। द्विधा भवति स्फुटति इत्यर्थः इति च पश्चात् दृष्टम्। ततः अग्रे सूत्रं पठितं प्रोपाभ्यां समर्थाभ्यां। समानार्थाभ्यां प्रोपाभ्यां परतः विद्यमानस्य क्रमधातोः आत्मनेपदत्वं भवति। समर्थाभ्याम् इत्यत्र तु शकन्ध्वादित्वात् पररूपम् इति उच्यते। प्रक्रामति गच्छति इति अर्थः दृष्टः। ततः उपक्रामति आगच्छति इति च अर्थः तत्र दृष्टः। तदनन्तरम् अनुपसर्गाद्वा इति सूत्रम् अग्रिमम् अस्माभिः पठितं। नाम उपसर्गस्य प्रयोगः यदि नास्ति क्रमधातुना सह तर्हि तु विकल्पेन आत्मनेपदत्वं क्रामति इत्यादीनि अपि भविष्यन्ति। क्रमते इत्यादीनि अपि भविष्यन्ति। ततः एषा अप्राप्तविभाषा भवति अनुपसर्गाद्वा इत्युक्तम्। अतएव तत्र वृत्त्यादिषु तु नित्यतया एव भवति विधानसामर्थ्यात्। परन्तु अनुपसर्गात् एतावता विकल्पेन पदत्वं न प्राप्तमासीत्। विधानं न प्राप्तमासीत्। एतेन विकल्पेन कृतम्।
ततः अपह्नवेज्ञः इति सूत्रं पठितम्। अपह्नवार्थे तत्र नाम अपलापार्थे ज्ञाधातोः आत्मनेपदं भवति। शतम् अपजानीते इति उदाहरणं दृष्टम्। अपलपति इत्यर्थः। ततः अग्रिमं सूत्रं पठितम्। अकर्मकाच्च। अकर्मकात् ज्ञाधातोः आत्मनेपदं भवति। सर्पिषः जानीते सर्पिषोपायेन प्रवर्तते इति तत्र अर्थः भवति। प्रवर्तनार्थोऽपि ज्ञाधातोः भवति, तत्र च अकर्मकत्वम् एव भवति इति। ततः सम्प्रतिभ्यामनाध्याने इति सूत्रमारब्धम्। अस्य सूत्रस्य उदाहरणानि अपि दृष्टानि। सूत्रस्य अर्थस्तु दृष्टः एव। अनाध्याने गम्यमाने सम्प्रतिभ्यां परतः विद्यमानस्य ज्ञाधातोः आत्मनेपदत्वं भवति इति दृष्टम्। उत्कण्ठापूर्वकं स्मरणम् आध्यानम् इति वक्ष्यते व्याख्यात्र। तद्भिन्नार्थे सम्प्रतिभ्यां परतः सम् एतस्मात् परतः अथवा प्रति इत्येतस्मात् परतः ज्ञाधातुः अस्ति चेत् तर्हि ततः परतः आत्मनेपदप्रत्ययविधानं कर्तव्यं, ज्ञातव्यम्। अतः शतं सञ्जानीते अवेक्षते इत्यर्थः। शतं प्रतिजानीते अङ्गीकरोति इत्यर्थः। प्रतिज्ञानम् अङ्गीकारः इत्यपि विशिष्टः अर्थः अस्माभिः तत्र दृष्टः। ततः गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थम् आसन्, ताः अपि पठामः, ततः अग्रे यास्यामः। कर्मकाच्चाज्ञः आत्मनेपदमिति शेषः। सर्पिषो जानीत इति अत्र ज्ञाधातुः प्रवृत्तौ वर्तते। ज्ञो वितर्थस्य करणे इति तृतीयार्थे षष्ठी। तदाह सर्पिषोपायेन प्रवर्तते इति अनुपसर्गाज्ञः इति वक्ष्यमाणेन एव सिद्धे सोपसर्गार्थमिदं। सर्पिषोऽनुजानीते सम्प्रतिभ्यामनाध्याने ज्ञः आत्मनेपदमिति शेषः अवेक्षत इत्यर्थः। अकर्मकत्वाभावात् पूर्वेण अप्राप्तिरिति भावः। एतावत्पर्यन्तः च व्याख्याभागः अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे 12 पाठः आत्मनेपदप्रकरणस्यास्य प्रवृत्तो भूत्। अधुना तावत् अस्माकं क्रमे तत्र अस्य तिङन्ते आत्मनेपदप्रकरणस्य 13 पाठः तत्र आरब्धो भवति। अस्य 13 पाठस्य आरम्भे अधुना अस्माभिः गते पाठे यदा आरब्धं सूत्रं सम्प्रतिभ्यामनाध्याने इति, तत्रत्यः अवशिष्टः विचारः कर्तव्यः वर्तते। तत्र व्याख्याता कथयति अनाध्याने किं नाम मूले उक्तः यः अग्रे विचारः अथवा उच्यमानः वर्तते यः विचारः, तस्य विचारस्यापि प्रतिपादनात् पूर्वं प्रत्युदाहरणचर्चा एतेन क्रियमाणा वर्तते। समीचीनं। नाम तत्र सम्प्रतिभ्याम् अनाध्याने इत्युच्यते। कुतः, किमर्थम् इति चेत् मातरं सञ्जानाति। मातरं सञ्जानाति इत्यत्र आध्यानं वर्तते। नाम अनाध्यानं नास्ति।
तर्हि अत्र आध्यानं वर्तते, अनाध्यानं नास्ति, कथं ज्ञातव्यं? तदर्थम् आध्यानमिति शब्दस्य अर्थः खलु ज्ञातव्यः। अतः तत् कथयति व्याख्यातः अग्रे। उत्कण्ठापूर्वकं स्मरणम् आध्यानम् इति। उत्कण्ठापूर्वकं यत् स्मरणं भवति तद् आध्यानम् इत्युच्यते। एवं खलु। ततः अग्रे कथयति। तर्हि उत्कण्ठापूर्वकं स्मरणम् अत्र अस्ति क्व मातरं सञ्जानाति इति कृत्वा प्रकृते आत्मनेपदविधानमपि न भवति। एवं खलु। अतः प्रकृते परस्मैपदविधानमेव भवति। सम् उपसर्गपूर्वकात् अस्माभिः एतावता ज्ञाधातोः परस्मैपदरूपाणि नोक्तानि सन्ति खलु। यद्यपि मूले न आगतानि सन्ति, मूले आयास्यन्ति, अतः यदा आयास्यन्ति तदैव वदिष्यामः। अस्तु, भवतु नाम। इदानीम् अग्रिमः यः विचारः प्रकृते उच्यमानः वर्तते, तदर्थं पूर्वपक्षम् अवतरणिकारूपं निबध्नन् कथयति व्याख्याता। ननु यदा आध्याने कर्मणः शेषत्वविवक्षया षष्ठीम् आश्रित्य मातुः सञ्जानाति इति प्रयुज्यते, एवं खलु मानव, तदा सम्पूर्वः जानाति हि अयम् अकर्मकः इति स्थितिः। एवं खलु। अत्र अकर्मकाच्च इति साक्षात् पूर्वम् अस्माभिः सूत्रं पठितं खलु। तस्यापि अत्र सम्बन्धः अस्ति वा न वा इत्येतस्मिन् विषये अपि चर्चा करिष्यते। यद्यपि शतं सञ्जानीते, शतं प्रतिजानीते इत्यादिषु नाम उदाहरणव्यवहारं दृष्ट्वा तु अस्य सकर्मकत्वमेव अनुभूयते। पुनः पश्यामः, पुनः पङ्क्तिं पठामः। यदा आध्याने, व्याख्यातारं पश्यामः, यदा आध्याने कर्मणः शेषत्वविवक्षया षष्ठीम् आश्रित्य मातुः सञ्जानाति इति प्रयुज्यते, तदा सम्पूर्वः जानाति हि अयम् अकर्मकः इति स्थितिः। शेषत्वविवक्षया षष्ठीम् आश्रित्य, षष्ठ्याः प्रयोगेण तत्र सम्बन्धविवक्षा खलु जायते। कर्मणः तत्र उपस्थितिः तर्हि न भवति। कर्मणः शेषत्वविवक्षा, नाम कर्मादीनामपि शेषत्वविवक्षायां षष्ठ्येव इति कारके पठितं खलु। तदवस्थायाम् अत्र अकर्मकत्वं स्यात् खलु। एवं खलु कथयति। अकर्मक इति स्थितिः कथयति। तत्र सम्प्रतिभ्यामनाध्याने इति आत्मनेपदस्य अप्रवृत्तावपि। एवं खलु। अकर्मकाच्च इति सूत्रेण आत्मनेपदं दुर्वारं मानव। तत्र आध्यानार्थः अस्ति, अतः सम्प्रतिभ्यामनाध्याने इत्यनेन आत्मनेपदत्वं न प्रवर्तते, परन्तु गतसूत्रम् अस्ति खलु अकर्मकाच्च। अकर्मकत्वं च कथम् अत्र आयातमिति व्याख्यात्रा उक्तमेव खलु। नाम सम्बन्ध एवं कर्मणः सम्बन्धविवक्षया, शेषत्वविवक्षया, तदेव कथयति। तत्र अनाध्याने इत्यभावः। अकर्मकाच्च इत्यत्र तु अनाध्याने इति नास्ति खलु, तत्र तु आध्याने इत्येव अस्ति खलु। अतः तेन अत्र आत्मनेपदं प्राप्यमाणं वर्तते। क्व? मातुः सञ्जानाति इत्यत्र कथयति। सम्प्रतिभ्याम् इत्यत्र अनाध्यानग्रहणस्य मातरं सञ्जानाति इति सकर्मके चरितार्थत्वात् इति आह। सम्प्रतिभ्याम् इत्यत्र अनाध्यानग्रहणं तर्हि व्यर्थम् इति न वक्तव्यं। कुतः? मातरं सञ्जानाति, यत्र शेषत्वविवक्षया षष्ठी नोच्यते, द्वितीयैव अस्ति, तत्र आत्मनेपदत्वं न भवतु इत्येतदर्थम् अनाध्याने इत्येतस्य चारितार्थ्यम्
अस्ति एव खलु, तस्य प्रयोजनमस्ति एव खलु। अतः इदं व्यर्थं सूत्रमिति वक्तुं न शक्यते। यत् तत्र वैयर्थ्यं प्रतिपाद्य व्यर्थं च ज्ञापयति। यत् मातुः सञ्जानाति इत्यत्रापि आत्मनेपदत्वमेव भवतु, परस्मैपदत्वं न भवतु इति तु वक्तुं न शक्यते। अस्य भिन्नप्रयोजने भिन्नस्थले सति चारितार्थ्यमस्ति, परन्तु गतसूत्रात् तत्र आत्मनेपदं प्राप्यमाणमस्ति खलु। कथयति इत्यतः आह किमाह, तर्हि एतावता किं नाम किं जातमस्ति। गतसूत्रात् आत्मनेपदप्रत्ययविधानं मातुः सञ्जानाति इत्यत्रापि प्राप्यमाणं वर्तते, तद्वारणीयमस्ति। कथयति अनाध्यानेति योगो विभज्यते, मूले पङ्क्तिरस्ति खलु। नाम सूत्रद्वयं क्रियते, किं सम्प्रतिभ्याम् इत्येकम्, अनाध्याने इति चापरं। व्याख्याता तदेव कथयति, ततश्च सम्प्रतिभ्यामित्येको योगः, नाम एकं सूत्रं सम्प्रतिपूर्वाज्ञः आत्मनेपदमित्यर्थः। अग्रे कथयति अनाध्याने इति योगान्तरम्, एवं खलु, इति भिन्नः योगः। अग्रे कथयति अनाध्याने सम्प्रतिभ्याम् आत्मनेपदमित्यर्थः। द्वितीयस्य योगस्य अनाध्याने सम्प्रतिभ्याम् आत्मनेपदमित्यर्थः। सत्यं, प्रथमस्य सम्प्रतिभ्याम् इत्यस्य कोऽर्थः उक्तः खलु व्याख्यात्रा, सम्प्रतिभ्यां ज्ञः आत्मनेपदमित्यर्थः। न सम्प्रतिभ्यां प्रतः ज्ञ इति धातुः, तस्मात् आत्मनेपदं भवति। अनाध्याने इत्येतस्य सूत्रस्य कोऽर्थः, सम्प्रतिभ्याम् आत्मनेपदमित्यर्थः। सम्प्रतिभ्यां ज्ञधातोः अनाध्याने आत्मनेपदमित्यर्थः। तर्हि कः व्यत्यासः इति चेत् गतसूत्रे अनाध्यानप्रतिबन्धः नास्ति, अस्मिन् सूत्रे तु अनाध्यानमपि आयाति। ततः किमित्यतः अकर्मकाच्चेति, मूले पश्यन्तु। तत्सामर्थ्यात् अकर्मकाच्च इति प्राप्तिरपि बाध्यते। कथयति नाम अकर्मकाच्च इत्यनेन प्राप्यमाणं यदासीत् मातुः सञ्जानाति इत्यत्र तदपि बाधितं भवति, एवं खलु प्रथमसूत्रद्वारा। अतः मातुः सञ्जानाति इत्येव प्रयोक्तव्यमिति भावः। अग्रे कथयति तत्सामर्थ्यात् इति मूले यदुक्तं तस्य प्रयोजनाय इतोपि व्याख्याता विशेषं कथयन्नस्ति। ननु अनन्तरस्येति न्यायेन, कः न्यायः नाम परिभाषा पूर्वं पठिता खलु एषा, अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा। कथयति इति न्यायेन सम्प्रतिभ्याम् इत्यस्यैव बाधः युक्तः, केन, सम्प्रतिभ्याम् अनाध्याने अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा अनाध्याने इत्यनेन सूत्रेण अनन्तरस्य नाम सम्प्रतिभ्याम् इत्येतस्य एव बाधः स्यात्, न तु अकर्मकाच्च इत्येतस्य। कथयति इत्यतः आह तत्सामर्थ्यात्, नाम योगविभागसामर्थ्यात् अकर्मकाच्च इत्येतस्यापि बाधो भविष्यति इति भावः। कथयति एकसूत्रत्वेन एव सिद्धे अनाध्याने इति योगविभागात् व्यवहितस्यापि बाधः। व्यवहितः कः, अकर्मकाच्च, यदा योगविभागं कुर्मः, यतः मध्ये सम्प्रतिभ्याम् इत्यनेन व्यवधानं खलु क्रियते इत्यर्थः, इति अर्थः उच्यते, एवं खलु। अग्रे ननु मातरं मातुः वा सञ्जानाति इत्यत्र मातुः कर्मत्वात् द्वितीयैव युक्ता इत्यतः आह कर्मणः शेषत्वविवक्षायां षष्ठीति। तत्र मूले उच्यते खलु मातरं मातुर्वा सञ्जाना, शेषत्वविवक्षायां षष्ठी भवति। यदा शेषत्वविवक्षा न, तदा तु कर्मणि द्वितीयैव अस्ति, एवं खलु। कथयति न चैवमपि, व्याख्यातारं पश्यामः, सः कांश्चन विचारान् इतोपि वदन्नस्ति। न चैवमपि अधिकर्थते येषां कर्मणि इति षष्ठ्येव स्यात्
न तु द्वितीया इति वाच्यं। कथयति तत्र शेष इत्यनुवर्त्य कर्मणः शेषत्वविवक्षायां षष्ठी, कर्मत्वविवक्षायां तु द्वितीया इति अभ्युपगमात्। तत्रापि शेष इत्यस्य एव अनुवर्तनं कर्तव्यं। क्व अधिकर्तते येषां कर्मणि, पूर्वं कारके पठितं खलु सूत्रम्। अग्रे कथयति न चैवं सति षष्ठीशेषे इत्यनेन एव सिद्धत्वात् अधिकर्तते येषां कर्मणि इति व्यर्थमिति वाच्यम्। मातुस्मरणमित्यादौ शेषषष्ठ्याः समासाभावार्थत्वात् इति कारकाधिकारे प्रपञ्चितम्। एवं खलु। अपि च समासाभावः तु समासे षष्ठीसमासनिरूपणावसरे पठितः, षष्ठीसमासनिषेधनिरूपणावसरे पठितः। प्रतिपदविधान षष्ठी न समस्यते इति वाच्यम् इति खलु। तदर्थं प्रकृते नाम अधिकर्ततेषाम् इत्येतस्य वैयर्थ्यं तु न मन्तव्यं, तस्य समासाभावः प्रयोजनं भवति इति अवगन्तव्यम्। अतः प्रकृते अपि भवन्तः तादृशान् संशयान् न कुर्वन्तु इति। एवं खलु। नाम एते मूले अनुक्ताः केचन विचाराः, परन्तु अस्माभिः अवगन्तुं शक्यन्ते। कुतः? यतः वयं कारकं पठित्वा आगताः स्मः, अतः। समीचीनम्। अस्तु, ततः किं कथयति इति पश्यामः। आम्, तत्र अग्रिमं सूत्रम् आरभ्यमाणं वर्तते, परन्तु वयं सञ्जानाति नाम समुपकरपूर्वज्ञाधातोः आत्मनेपदपक्षे अपि रूपाणि वदिष्यामः। लटि सञ्जानाति, सञ्जानीतः, सञ्जानन्ति, सञ्जानासि, सञ्जानीथः, सञ्जानीथ, सञ्जानामि, सञ्जानीवः, सञ्जानीमः। लिटि संजज्ञौ, संजज्ञतुः, संजज्ञुः, संजज्ञाथ, संजज्ञिथ, संजज्ञथुः, संजज्ञ, संजज्ञौ, संजज्ञिव, संजज्ञिम। लुटि संज्ञाता, संज्ञातारौ, संज्ञातारः, संज्ञातासि, संज्ञातास्थः, संज्ञातास्थ, संज्ञातास्मि, संज्ञातास्वः, संज्ञातास्मः। लृटि संज्ञास्यति, संज्ञास्यतः, संज्ञास्यन्ति, संज्ञास्यसि, संज्ञास्यत्थः, संज्ञास्यथ, संज्ञास्यामि, संज्ञास्यावः, संज्ञास्यामः। लोटि संजानातु, संजानीतात्, संजानीतां, संजानन्तु। मध्यमे संजानीहि, संजानीतात्, संजानीतं, संजानीत। उत्तमे संजानानि, संजानाव, संजानाम। लङि समजानात्, समजानीतां, समजानन्, समजानाः, समजानीतं, समजानीत, समजानां, समजानीव, समजानीम। विधिनि संजानीयात्, संजानीयातां, संजानीयुः, संजानीयाः, संजानीयातं, संजानीयाथ, संजानीयां, संजानीयाव, संजानीयाम। ततः आशीर्लिङि संज्ञायात्, संज्ञायास्तां, संज्ञायासुः, संज्ञायाः, संज्ञायास्तं, संज्ञायास्त, संज्ञायासं, संज्ञायास्व, संज्ञायास्म। लुङि समज्ञासीत्, समज्ञासिष्टां, समज्ञासिषुः, समज्ञासीः, समज्ञासिष्टं, समज्ञासिष्ट, समज्ञासिषं, समज्ञासिष्व, समज्ञासिष्म। लृङि समज्ञास्यत्, समज्ञास्यतां, समज्ञास्यन्, समज्ञास्यः, समज्ञास्यतं, समज्ञास्यत, समज्ञास्यं, समज्ञास्याव, समज्ञास्याम इति इमानि रूपाणि अत्र भवन्ति। इदानीम् अग्रिमं सूत्रम् अस्माभिः आरभ्यते, पठ्यते।
व्याख्याता इङ्गितं करोति भासनोपसम्भाषा मूले पश्यामश्चेत् भासनोपसम्भाषा ज्ञानयत्नविमुक्त्युपमन्त्रणेषु वादाः। समीचीनम्। इदानीं वादधातोः विषये विशेषः पठ्यते। सूत्रे भासनोपसम्भाषा ज्ञानयत्नविमुक्त्युपमन्त्रणेषु इति प्रथमं सप्तम्यन्तं पदं भवति। वादाः इति च पञ्चम्यन्तं पदं भवति। समीचीनं। तत्र भासनञ्च उपसम्भाषा च ज्ञानञ्च यत्नश्च विमतिश्च उपमन्त्रणञ्च। भासनोपसम्भाषा ज्ञानयत्नविमुक्त्युपमन्त्रणानि तेषु भासनोपसम्भाषा ज्ञानयत्नविमुक्त्युपमन्त्रणेषु एवं सप्तम्यन्तम् इतरेतरयोगद्वन्द्वान्वितमिदं पदं द्वन्द्वयुक्तम् इदम् इतरेतरयोगद्वन्द्वयुक्तम् इदं पदम् अत्र अवगन्तव्यम्। समीचीनम्। अत्रापि तादृशः विचारः अस्ति यथा अस्माभिः सम्माननोत्सञ्जनाचार्यकरणज्ञान इत्यादिषु पठितः। केचन धातोः वाच्याः, केचन तु तत्र धातोः साक्षात् वाच्याः न, परन्तु अर्थपोषकाः इव जायन्ते। पश्यामः किम् उच्यते। व्याख्याता कथयति आत्मनेपदमिति शेषः, नाम अनुदात्तङ्गित आत्मनेपदम् इत्यतः आत्मनेपदमिति पदम् अनुवर्तते इति भावः। समीचीनम्। ततः कथयति इतरे इति मूले पश्यामः। तु उपसम्भाषोपमन्त्रणे धातोर्वाच्ये। सूत्रस्य अर्थः स्पष्टः खलु। कोऽर्थः नाम येषु येषु अर्थेषु गम्यमानेषु भासनादयः ये अर्थाः सन्ति गम्यमानेषु वदधातोः तत्र आत्मनेपदप्रत्ययविधानं भवति इति भावः। किमुच्यते? उपसम्भाषोपमन्त्रणे धातोः वाच्ये उपसम्भाषा इति अर्थः, उपमन्त्रणम् इति च अर्थः। धातोः एव अर्थः वर्तते इति भावः। इतरे प्रयोगोपाधयः, अन्ये ये सन्ति अर्थाः ते प्रयोगकारणात् उपाधिद्वारा उपलब्धाः भवन्ति इति भावः। उपाधिर्नाम प्रयोगोपाधयः नाम कोऽर्थः? तत्र व्याख्याता कथयति इतरे भासनज्ञानादयः प्रयोगोपाधयः इति इदं सम्माननोत्सञ्जन इति व्याख्यातम् इत्यत्र व्याख्यातं प्राक्। पश्यन्तु तत्र किमुक्तमासीत्? इतरे प्रयोगोपाधयः। कथं तत्र प्रयोगोपाधयः इत्यस्य व्याख्यानं कृतमिति चेत् वाच्यत्वाभावेपि आर्थिकाः सत्तामात्रेण शब्दप्रयोगे निमित्तीभूताः इत्यर्थः। साक्षात् धातोः वाच्यत्वं न भजन्ते, नाम धातोः अर्थभूताः एते न सन्ति। एवं खलु। तथापि आर्थिकाः नाम अर्थविशेषं भजमानाः सत्तामात्रेण शब्दप्रयोगे निमित्तीभूताः। तत्रापि साक्षात् एतेषां शब्दत्वेन प्रयोगः न भवति उदाहरणे, परन्तु आर्थिकाः सन्तः सत्तामात्रेण एतेषाम् अर्थविशेषस्य काचित् सत्ता तत्र भवति उदाहरणे। एवं खलु। अतः इतरे प्रयोगोपाधयः वर्तन्ते इति तद्वदेव अत्रापि अस्माभिः अवगन्तव्यम् इति भावः व्याख्यातुः। अग्रे कथयति भासनं तु तत्तदाक्षेपेषु समाधानाय नवनवयुक्ति
उल्लेखः नवनवयुक्त्युल्लेखः इति नाम किं नाम भासनं तस्य अत्र उदाहरणं नाम अर्थः उच्यमानः वर्तते। किं भासनं तत्तदाक्षेपेषु नाम तेषु तेषु आक्षेपेषु सत्सु समाधानाय नवनवयुक्त्युल्लेखः नवा नव नूतना नूतनान् युक्तिः या युक्तेः उल्लेखः तत्र भासनम् इत्युच्यते इति भावः। इतोपि अर्थस्पष्टता उदाहरणे भविष्यति। शास्त्रे वदते इत्यस्ति खलु विषयसप्तम्येषा क्व शास्त्रे अर्थः मूलेऽपि उच्यमानः अस्ति भासमानो ब्रवीति इत्यर्थः। भासमानः इति कथयति नवनवयुक्तिः उल्लिखति इत्यर्थः। एवं खलु अग्रे शास्त्रे वदते इति विषयसप्तमी इति पूर्वमुक्ता एव खलु विषयसप्तमी व्यवहरति इत्यर्थः। एवं खलु द्विरुक्तिः जायमाना अस्ति वा नाम शास्त्रे वदति इति विषयसप्तमी इति तु पूर्वमुक्तं खलु विषयसप्तम्येषा व्यवहरति इति तु अस्तु नाम वदति इत्येतस्य व्यवहरति इत्यर्थः। कथयति व्यवहारश्च ज्ञानं विना न सम्भवति इति ज्ञानम् आर्थिकं ज्ञात्वा व्यवहरति इति फलितम् एवं खलु भासमानो ब्रवीति इत्यर्थः नाम वस्तुतः तत्र भास इति दीप्त्यर्थकः अपि धातुः नाम प्रकाशमानः ब्रवीति परन्तु तदेव नाम सम्यक्तया स्वकीयपक्षे दृढतया स्थित्वा शास्त्रे नवनवयुक्तिभिः उल्लिखति नवनवयुक्तिभिः तत्र उल्लेखं करोति नाम अयं विषयः अस्माकं शास्त्रे अत्र अस्ति एवमस्ति अत्र एवं शास्त्रे विधानमस्ति एवम् अपेक्षिते समये भासमान इव ब्रवीति इति भासमानार्थे वदधातोः भासमानार्थकस्य नैव भासमानार्थे गम्यमाने वदधातोः आत्मनेपदत्वं भवति इति भावः। समीचीनम्। अत्र आत्मनेपदपक्षे एकवारं रूपाणि वयं वदिष्यामः ततः अग्रे गमिष्यामः। तत्र लटि वदते वदेते वदन्ते वदसे वदेथे वदध्वे वदे वदावहे वदामहे लिटि तु वचिसोपयेदादिनाङ्कितित्वेन सम्प्रसारणं समर्थव्यम्। ऊदे ऊदाते ऊदिरे अभ्यासकार्यादिकं कृत्वा ऊदिशे ऊदाथे ऊदिध्वे ऊदे ऊदिवहे ऊदिमहे। लुटि वदिता वदितारो वदितारः वदितासे वदितासाथे वदिताध्वे वदिताहे वदितास्वहे वदितास्महे। लृटि वदिष्यते वदिष्येते वदिष्यन्ते वदिष्यसे वदिष्येथे वदिष्यध्वे वदिष्ये वदिष्यावहे वदिष्यामहे। लोटि वदतां वदेतां वदन्तां वदस्व वदेथां वदध्वं वदै वदावहै वदामहै। लङि अवदता अवदेताम् अवदन्ता अवदथाः अवदेथाम् अवदध्वम् अवदे अवदावहि अवदामहि। विधिलिङि वदेता वदेयातां वदेरन् वदेथाः वदेयाथां वदेध्वं वदे अवदेवहि वदेमहि। आशिलिङि अत्रापि सम्प्रसारणं द्रष्टव्यं। निमित्तेषु सत्सु उदिशीष्ट उदिशीयास्ताम् उदिशीरन् उदिशीष्ठाः उदिशीयास्थाम् उदिशीध्वम् उदिशीय उदिशीवहि उदिशीमहि। ततः लङि क्षन्तव्यः लुङि अवदिष्टा अवदिशाताम् अवदिशत अवदिष्ठाः अवदिशाथाम् अवदिध्वम् अवदिशि अवदिष्वहि अवदिष्महि। लृङि अवदिष्यता अवदिष्येताम् अवदिष्यन्त अवदिष्यथाः अवदिष्येथाम् अवदिष्यध्वम् अवदिष्ये अवदिष्यावहि अवदिष्यामहि इति अत्र एवं रूपाणि अवगन्तव्यानि। समीचीनम्। व्याख्याता कथयति क्षेत्रे विवदन्ते। मूले तावत् क्षेत्रे विवदन्ते इति
उपसम्भाषा उपसान्त्वनं भृत्यान् उपवदते सान्त्वयति इत्यर्थः। ज्ञाने शास्त्रे वदते यत्ने क्षेत्रे वदते इति अस्ति खलु मूले। विमतौ क्षेत्रे विवदन्ते एवमेवम्। अस्तु, सः तु अग्रे बहु अग्रे गतवान् व्याख्याता। ततः पूर्वम् अन्येषु अर्थेषु अपि तत्र उदाहरणानि यानि उक्तानि सन्ति, तानि उदाहरणानि अपि अत्र वयं पश्यामः। अग्रे गच्छति। उपसम्भाषा उपसान्त्वनं नाम उपसम्भाषा इत्येतस्य अर्थं कथयति आदौ किम्? उपसान्त्वनं नाम सान्त्वनायाः दानं कस्यचित् कृते अथवा सान्त्वनाकरणम् उपसम्भाषा इति शब्दस्य अर्थो भवति। एवं खलु? ततः उदाह्रियते भृत्यान् उपवदते इति। सान्त्वयति इत्यर्थः। भृत्यानां कृते सान्त्वनां यच्छति, सान्त्वनां ददाति इत्यर्थः। एवं खलु? अग्रे कथयति। अग्रे अग्रिमः विषयः अस्ति, परन्तु उपसर्गपूर्वकतया अपि रूपाणि वदामः। तत्र लटि उपवदते उपवदेते उपवदन्ते उपवदसे उपवदेथे उपवदध्वे उपवदे उपवदावहे उपवदामहे। समीचीनम्। ततः तत्र लिटि तदेव उप इति उपसर्गस्तु अस्ति एव। पूर्वम् ऊदे ऊदाते ऊदिरेति उक्तं खलु। उप इत्येतस्मिन् उपसर्गे सति गुणः भविष्यति तावदेव। अतः उपोदे उपोदाते उपोदिरे उपोदिशे उपोदाथे उपोदिध्वे उपोदे उपोदिवहे उपोदिमहे। लुटि उपवदिता उपवदितारौ उपवदितारः उपवदितासे उपवदितासाथे उपवदिताध्वे उपवदिताहे उपवदितास्वहे उपवदितास्महे। लृटि उपवदिष्यते उपवदिष्येते उपवदिष्यन्ते उपवदिष्यसे उपवदिष्येथे उपवदिष्यध्वे उपवदिष्ये उपवदिष्यावहे उपवदिष्यामहे। लोटि उपवदताम् उपवदेताम् उपवदन्ताम् उपवदस्व उपवदेथाम् उपवदध्वम् उपवदयि उपवदावहै उपवदामहै। लङि उपावदता उपावदेताम् उपावदन्ता उपावदथाः उपावदेथाम् उपावदध्वम् उपावदे द्विवचने उपावदा वहि उपावदामहि। विधिनि उपवदेता उपवदेयाताम् उपवदेरन् उपवदेथाः उपवदेयाथाम् उपवदेध्वम् उपवदेया उपवदेवहि उपवदेमहि। आशीर्लिङ्गि उपोदिशीष्ट उपोदिशीयास्ताम् उपोदिशीर्न् उपोदिशीष्ठाः उपोदिशीयास्थाम् उपोदिशीध्वम् उपोदिशीया उपोदिशीवहि उपोदिशीमहि। लुङि उपावदिष्ट उपावदिशाताम् उपावदिशता उपावदिष्ठाः उपावदिशाथाम् उपावदिध्वम् उपावदिशि उपावदिष्वहि उपावदिष्महि। लृङि उपावदिष्यता उपावदिष्येताम् उपावदिष्यन्ता उपावदिष्यथाः उपावदिष्येथाम् उपावदिष्यध्वम् उपावदिष्ये उपावदिष्यावहि उपावदिष्यामहि। समीचीनम्। अग्रे ज्ञाने शास्त्रे वदते। एवं खलु? ज्ञानार्थः अत्र वर्तते। शास्त्रे ज्ञानम् आवहति इत्यर्थः। शास्त्रे वदते। अत्र वदते वदेते वदन्ति इत्यादीनि उदाहरणानि तत्र पूर्वम् उक्तान्येव। नाम उपसम्भाषार्थे शास्त्रे वदते तत्रापि समानमेव उदाहरणं दृष्टं खलु। अर्थभेदः सम्यक्। ततः
भासनोपसम्भाषाज्ञानं यत्नार्थे अग्रे उदाहरणं करोति। क्षेत्रे वदते खलु, क्षेत्रे यत्नं करोति, नाम तत्र क्षेत्रं नाम केदारः तत्र गत्वा सम्यक्तया यत्नं करोति, सम्यक्तया सस्यानि सम्यक्तया धान्यानि भवेयुः इत्येतदर्थं। सम्यक् वदते वदेते वदन्ते इति उदाहरणानि पूर्वदेव भवन्ति। अग्रे विमतौ क्षेत्रे विवदन्ते। अत्र विमत्यर्थः वर्तते। व्याख्याता कथयति क्षेत्रे विवदन्ते विरुद्धं व्यवहरन्ति इत्यर्थः। विरुद्धव्यवहारश्च वैमत्यमूलकः इति विमतिः आर्थिकी इति। एवं खलु। अत्र विमत्यर्थे सति वदधातोः वदधातोः आत्मनेपदत्वम् अत्र भवति। नाम धातोः विमतिः इति साक्षात् अर्थः नास्ति अत्र इति भावः। एवं खलु। क्षेत्रविषये भिन्नां भिन्नां मतिं स्थापयन्ति इति भावः। तत्र क्षेत्रे एवं बीजारोपणं करोति चेत् भवतः लाभः, एवं करोति चेत् तथा अपेक्षितः लाभः न भविष्यति धान्यादीनाम्। अपरः न तथा न, भवता सम्यक् नोच्यते वस्तुतः एवमस्ति, अत्र क्षेत्रस्य विषये भिन्नप्रकारेणैव वपनादिकमत्र कर्तव्यं भवेत्। अपि च क्षेत्रशब्दात् अत्र केदारार्थ एव ग्राह्यः इत्यपि नास्ति, भिन्नार्थोऽपि गृहीतुं शक्यः। एवं खलु। अतः विवदन्ते इति उदाहरणं दत्तं वर्तते वि उपसर्गपूर्वकतया। अतः वि उपसर्गपूर्वकतया अपि रूपाणि वदामः। विवदते विवदेते विवदन्ते विवदसे विवदेथे विवदध्वे विवदे विवदावहे विवदामहे। लिटि व्यूदे व्यूदाते व्यूदिरे व्यूदिषे व्यूदाथे व्यूदिध्वे व्यूदे व्यूदिवहे व्यूदिमहे। लुटि विवदिता विवदितारौ विवदितारः विवदितासे विवदितासे विवदितासाथे विवदिताध्वे विवदिताहे विवदितास्वहे विवदितास्महे। लृटि विवदिष्यते विवदिष्येते विवदिष्यन्ते विवदिष्यसे विवदिष्येथे विवदिष्यध्वे विवदिष्ये विवदिष्यावहे विवदिष्यामहे। लोटि विवदतां विवदेतां विवदन्तां विवदस्व विवदेथां विवदध्वं विवदै विवदावहै विवदामहै। लङि व्यवदता व्यवदेतां व्यवदन्ता व्यवदथाः व्यवदेथां व्यवदध्वं व्यवदे व्यवदावहि व्यवदामहि। विधिलिङि विवदेता विवदेयातां विवदेरन् विवदेथाः विवदेयाथां विवदेध्वं विवदेया विवदेवहि विवदेमहि। इमानि विधिलिङि। लुङि क्षन्तव्यः, तत्र आशीर्लिङि वक्तव्यानि खलु। व्युदिशिष्ट व्युदिशीयास्तां व्युदिशीरन् व्युदिशिष्ठाः व्युदिशीयास्थां व्युदिशीढ्वं व्युदिशीय व्युदिशीवहि व्युदिशीमहि। ततः लङि व्यवदिष्ट व्यवदिशातां व्यवदिशत व्यवदिष्ठाः व्यवदिशातां व्यवदिढ्वं व्यवदिशि व्यवदिष्वहि व्यवदिष्महि। लृङि व्यवदिष्यत व्यवदिष्येतां व्यवदिष्यन्त व्यवदिष्यथाः व्यवदिष्येतां व्यवदिष्यध्वं व्यवदिष्ये व्यवदिष्यावहि व्यवदिष्यामहि इति। इमानि अत्र रूपाणि भवन्ति। अग्रे उपमन्त्रणम् उपच्छन्दनम् उपच्छन्दनम् इति।
उपवदते प्रार्थयते इत्यर्थः। व्याख्याता उपवदयति उपपूर्वस्य वदेः प्रार्थनम् अर्थः, तत्र प्रार्थयते इत्यर्थः नाम। तर्हि आहत्य उपमन्त्रणं नाम प्रार्थना, अर्थात् उपच्छन्दनं नाम प्रार्थना इत्येव वक्तव्यं भवेत् खलु। समीचीनम्। अतः अत्रापि उपवदते उपवदेते उपवदन्ते इत्यादीनि रूपाणि भृत्यानुपवदते इत्यत्र यथा दृष्टानि तद्वदेव, नास्ति अर्थभेदः। क्षन्तव्यः, रूपभेदः नास्ति, अर्थभेदस्तु अस्ति एव। एवं खलु इति एतावान् विशेषः भासनोपसम्भाषाज्ञान इत्यादि सूत्रे भवति इति सूत्रस्थः भवति। सम्यक्। अधुना अग्रिमं सूत्रं वयं पठामः, पश्यामः। व्याख्याता इङ्गितं करोति व्यक्तवाचां, मूले पश्यामश्चेत् व्यक्तवाचां समुच्चारणे इत्यस्ति। एवं खलु। तत्र व्यक्तवाचाम् इति षष्ठ्यन्तं भवति। समुच्चारणे इति सप्तम्यन्तं भवति। तत्र व्यक्ताः वाचः येषां ते व्यक्तवाचः इति अग्रिमविवरणद्वारा स्पष्टीभविष्यति। बहुव्रीहिः अत्र अस्ति इति। बहुव्रीहिः द्वारा सङ्गतिः भवति वा इति अपि द्रष्टव्यम्। समुच्चारणे सम्यक्तया समुच्चारणं तस्मिन् समुच्चारणे पश्यामः। भासनोपसम्भाषाज्ञाने इत्यस्मात् सूत्रात् वदः इत्यनुवर्तते। अनुदात्तं यदा आत्मनेपदम् इत्यतः आत्मनेपदम् इति च अत्र सम्पद्यते। व्याख्याता किं कथयति इति पश्यामः। व्यक्ताः, सत्यं बहुव्रीहिरेव, व्यक्ताः अज्झलभेदेन स्पष्टोच्चारिताः वाचः शब्दाः येषां ते इति विग्रहः। सम्यक्तया अचः के हलः के इति अज्झलभेदेन स्पष्टतया ज्ञायन्ते वाचः येषां, नाम तादृश्यः व्यक्ताः वाचः येषां ते व्यक्तवाचः, तेषां व्यक्तवाचाम्। एवं खलु इति अत्र विग्रहः व्याख्यात्रापि उक्तः। व्याख्यात्रा उक्तः, अस्माभिः अयमपि पठितः। कथयति समित्येकीभावे समुच्चारणे, अत्र समिति एकीभावे वर्तते। सदाह मनुष्यादीनाम् इति मूले सूत्रार्थः द्रष्टव्यः। मनुष्यादीनां सम्भूयोच्चारणे वदेः आत्मनेपदं स्यात्। सम्भूयोच्चारणे इति अर्थः कुतः? समुच्चारणे इत्यत्र सम् इति एकीभावार्थे प्रयुक्तस्य उपसर्गस्य कारणात् अयमर्थः आयाति। किं? सम्भूयोच्चारणे। सम्यक्। तत्र उदाह्रियते सम्प्रवदन्ते ब्राह्मणाः। सम्यक्। व्याख्याता सम्भूयोच्चारयन्ति इत्यर्थः इति अर्थः वर्तते। समीचीनम्। अत्र सम् अपि च प्र इति उपसर्गद्वयपूर्वकात् वदधातोः आत्मनेपदत्वमस्ति। उदाहरणानि वदामः सर्वेषु लकारेषु। लटि सम्प्रवदते, सम्प्रवदेते, सम्प्रवदन्ते, सम्प्रवदसे, सम्प्रवदेथे, सम्प्रवदध्वे, सम्प्रवदे, सम्प्रवदावहे, सम्प्रवदामहे। लिटि सम्प्रोदे, सम्प्रोदाते, सम्प्रोदिरे। एवं खलु। सम्प्रोदाथे, सम्प्रोदिरे,
नैव सम्प्रो दिशे सम्प्रोदाथे सम्प्रोदित्वे सम्प्रोदे सम्प्रोदिवहि सम्प्रोदिमहे लुटि सम्प्रवदिता सम्प्रवदितारौ सम्प्रवदितारः सम्प्रवदितासे सम्प्रवदितासाथे सम्प्रवदिताध्वे सम्प्रवदिताहे सम्प्रवदितास्वहे सम्प्रवदितास्महे लृटि सम्प्रवदिष्यते सम्प्रवदिष्येते सम्प्रवदिष्यन्ते सम्प्रवदिष्यसे सम्प्रवदिष्येथे सम्प्रवदिष्यध्वे सम्प्रवदिष्ये सम्प्रवदिष्यावहे सम्प्रवदिष्यामहे लोटि सम्प्रवदतां सम्प्रवदेतां सम्प्रवदन्तां सम्प्रवदस्व सम्प्रवदेथां सम्प्रवदध्वं सम्प्रवदै सम्प्रवदावहै सम्प्रवदामहै लङि सम्प्रावदता सम्प्रावदेतां सम्प्रावदन्ता सम्प्रावदथाः सम्प्रावदेथां सम्प्रावदध्वं सम्प्रावदे सम्प्रावदावहि सम्प्रावदामहि विधिनि सम्प्रवदेता सम्प्रवदेयातां सम्प्रवदेरन् सम्प्रवदेथाः सम्प्रवदेयाथां सम्प्रवदेध्वं सम्प्रवदेया सम्प्रवदेवहि सम्प्रवदेमहि आशीलिङ्गि सम्प्रोदिशीष्ठ सम्प्रोदिशीयास्तां सम्प्रोदिशीरन् सम्प्रोदिशीष्ठाः सम्प्रोदिशीयास्थां सम्प्रोदिशीध्वं सम्प्रोदिशीय सम्प्रोदिशीवहि सम्प्रोदिशीमहि लुङि सम्प्रावदिष्ट सम्प्रावदिशातां सम्प्रावदिशत सम्प्रावदिष्ठाः सम्प्रावदिशाथां सम्प्रावदिध्वं सम्प्रावदिषि सम्प्रावदिष्वहि सम्प्रावदिष्महि लृङि सम्प्रावदिष्यता सम्प्रावदिष्येतां सम्प्रावदिष्यन्ता सम्प्रावदिष्यथाः सम्प्रावदिष्येथां सम्प्रावदिष्यध्वं सम्प्रावदिष्ये सम्प्रावदिष्यावहि सम्प्रावदिष्यामहि इति इमानि रूपाणि भवन्त्यत्र सम्यक्। अधुना अग्रे अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। अनोरकर्मकात् नैव ततः पूर्वं प्रत्युदाहरणमेकमस्ति खलु, तत्तु न दृष्टं मया, पश्यन्नस्मि। नेह सम्प्रवदन्ति खगाः एवं खलु, खगानां व्यक्तवाक् न भवति खलु, एवं खलु। अतः अत्र आत्मनेपदं विधानमपि न भवति, परस्मैपदत्वमेव भवति इति भावः। तर्हि सम्प्र इति एतदुपसर्गद्वयपूर्वकात् वदधातोः परस्मैपदरूपाणि अपि वदामः। सम्प्रवदति सम्प्रवदतः सम्प्रवदन्ति सम्प्रवदसि सम्प्रवदथः सम्प्रवदथ सम्प्रवदामि सम्प्रवदावः सम्प्रवदामः लिटि सम्प्रोपाद सम्प्रोदतुः सम्प्रोदुः सम्प्रोदिथ सम्प्रोवदिथ सम्प्रोदथुः सम्प्रोदा सम्प्रोवद सम्प्रोवाद सम्प्रोदिव सम्प्रोदिम लुटि सम्प्रवदिता सम्प्रवदितारौ सम्प्रवदितारः सम्प्रवदितासि सम्प्रवदितास्थः सम्प्रवदितास्थ सम्प्रवदितास्मि सम्प्रवदितास्वः सम्प्रवदितास्मः लृटि सम्प्रवदिष्यति सम्प्रवदिष्यतः सम्प्रवदिष्यन्ति सम्प्रवदिष्यसि सम्प्रवदिष्यथः सम्प्रवदिष्यथ सम्प्रवदिष्यामि सम्प्रवदिष्यावः सम्प्रवदिष्यामः लोटि सम्प्रवदतु सम्प्रवदतात् सम्प्रवदतां सम्प्रवदन्तु सम्प्रवद सम्प्रवदतात् सम्प्रवदतं सम्प्रवदत सम्प्रवदानि सम्प्रवदाव सम्प्रवदाम लङि सम्प्रावदत सम्प्रावदतां सम्प्रावदन् सम्प्रावदः सम्प्रावदतं सम्प्रावदत सम्प्रावदं सम्प्रावदाव सम्प्रावदाम विधिलिङि सम्प्रवदेत् सम्प्रवदेतां सम्प्रवदेयुः सम्प्रवदेः सम्प्रवदेतं सम्प्रवदेत सम्प्रवदेम सम्प्रवदेयं सम्प्रवदेव सम्प्रवदेम आशीलिङि सम्प्रोद्यात् सम्प्रोद्यास्ता सम्यक् सम्प्रोद्यास्तां सम्प्रोद्यासुः सम्प्रोद्याः सम्प्रोद्यास्तं सम्प्रोद्यास्ता सम्प्रोद्यासं सम्प्रोद्यास्व सम्प्रोद्यास्म लुङि
सम्प्रावदीत् सम्प्रावदिष्टां सम्प्रावदिषुः सम्प्रावदीः सम्प्रावदिष्टं सम्प्रावदिष्टा सम्प्रावदिषं सम्प्रावदिष्व सम्प्रावदिष्म अत्र वृद्धिपक्षे अपि भवति। सम्प्रावादीत् सम्प्रावादिष्टां सम्प्रावादिषुः सम्प्रावादीः सम्प्रावादिष्टं सम्प्रावादिष्टा सम्प्रावादिषं सम्प्रावादिष्व सम्प्रावादिष्म लृङि सम्प्रावदिष्यत् सम्प्रावदिष्यतां सम्प्रावदिष्यन् सम्प्रावदिष्यः सम्प्रावदिष्यतं सम्प्रावदिष्यत सम्प्रावदिष्यं सम्प्रावदिष्याव सम्प्रावदिष्याम। समीचीनम्। अधुना अग्रिमं सूत्रं पठामः। अनोरकर्मकात् अनोः पञ्चम्यन्तम् अकर्मकात् इत्यपि पञ्चम्यन्तम्। समीचीनं। व्याख्याता कथयति व्यक्तवाचामित्यनुवृत्तं विषय षष्ठ्यन्तमाश्रीयते समुच्चारण इति निवृत्तं व्यक्तवाचाम् इति अनुवर्तते इति कथयति। अस्तु, तदाह व्यक्तवाग्विषयादिति मूले पश्यामः। व्यक्तवाग्विषयात् अनुपूर्वात् अकर्मकात् वदधातोः आत्मनेपदं स्यात्। व्यक्तवाग्विषयात् नाम मनुष्यकर्तृकात् इति कथयति। एवं खलु। अनुपूर्वकात् व्यक्तवाग्विषयकात् अकर्मकधातोः वद इत्येतस्मात् आत्मनेपदं भवति इति भावः। अनुवदते मूले अनुवदते कठः कलापस्य। एवं खलु। कठशाखाध्यायी यः अस्ति कठः सः कलापस्य कलापशाखाध्यायिनः अनुवदते। एवं खलु इति अत्र उदाहरणं भवति। यथा कलापशाखाध्यायी वदन्नस्ति तद्वत् कठशाखाध्यायी अपि वदन्नस्ति इति भावः। कथयति अनुवदते इति कथयति। अनुः सादृश्य व्याख्याता अनुः सादृश्य तुल्यार्थैररोपाभ्याम् इति षष्ठी पूर्वं सूत्रं पठितमस्ति। कठः कलापेन तुल्यं वदति इत्यर्थः। वस्तुतस्तु शेषषष्ठी इत्येव उचितं। तुल्यार्थैः इत्यत्र अत्रोपमाभ्याम् इति पर्युदासेन अनव्ययानामेव तुल्यार्थानां ग्रहणात् अन्यथा चन्द्रविमुखमित्यादावपि तृतीया षष्ठ्योः आपत्तेरित्यलम्। अस्तु, विभक्तिविषयविचारः कृतः खलु। अनुवदते कठः कलापस्य इति। समीचीनं। तर्हि आदौ अत्र रूपाणि वदामः। तत्र लटि अनुवदते अनुवदेते अनुवदन्ते अनुवदसे अनुवदेथे अनुवदध्वे अनुवदे अनुवदावहे अनुवदामहे लिटि अनूदे अनूदाते अनूदिरे अनूदिषे अनूदाथे अनूदिध्वे अनूदे अनूदिवहे अनूदिमहे लुटि अनुवदिता अनुवदितारौ अनुवदितारः अनुवदितासे अनुवदितासाथे अनुवदिताध्वे अनुवदिताहे अनुवदितास्वहे अनुवदितास्महे लृटि अनुवदिष्यते अनुवदिष्येते अनुवदिष्यन्ते अनुवदिष्यसे अनुवदिष्येथे अनुवदिष्यध्वे अनुवदिष्ये अनुवदिष्यावहे अनुवदिष्यामहे लोटि अनुवदताम् अनुवदेताम् अनुवदन्ताम् अनुवदस्व अनुवदेथाम् अनुवदध्वम् अनुवदै अनुवदावहै अनुवदामहै लङि अन्ववदत अन्ववदेताम् अन्ववदन्त अन्ववदथाः अन्ववदेथाम् अन्ववदध्वम् अन्ववदे अन्ववदावहि अन्ववदामहि विधिलिङि अनुवदेत अनुवदेयाताम् अनुवदेरन् अनुवदेथाः अनुवदेयाथाम् अनुवदेध्वम् अनुवदेया अनुवदेवहि अनुवदेमहि आशिलिङि अनूदिशीष्ट अनूदिशीयास्ताम् अनूदिशीरन् अनूदिशीष्ठाः अनूदिशीयास्थाम् अनूदिशीध्वम् अनूदिशीय अनूदिशीवहि अनूदिशीमहि लुङि अन्ववदिष्ट अन्ववदिषाताम् अन्ववदिषत अन्ववदिष्ठाः अन्ववदिषाथाम् अन्ववदिध्वम् अन्ववदिषि अन्ववदिष्वहि अन्ववदिष्महि लृङि अन्ववदिष्यत अन्ववदिष्येताम् अन्ववदिष्यन्त अन्ववदिष्यथाः अन्ववदिष्येथाम् अन्ववदिष्यध्वम् अन्ववदिष्ये अन्ववदिष्यावहि अन्ववदिष्यामहि। समीचीनम्। अत्र प्रत्युदाहरणानि कानिचन सन्ति, तानि अग्रिमपाठे द्रक्ष्यामः।
अद्यतनपाठस्तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च अस्माकं क्रमे तिङन्ते आत्मनेपदप्रकरणस्यास्य अयं 13 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।